Namaste devotees. Lord Ganesh is considered to be Parabrahma, hence he is very powerful Lord. The mantra that we are listening today is named as Sri Ganesha Stava Stotram. This stotra removes all obstacles of life and helps to lead a peaceful life. Listen to this stotra for at least 21 times daily. This is not a very big stotra, hence this stotra will not take more of your time. Just play the stotra in the mobile and listen to the stotra with utmost devotion. Before listening to the stotra, if you are new to the channel, subscribe the channel, press the nearby bell icon and select all option. Ajam nirvikalpam nirakaramekam niranandamanandamadvaita purnam परं निर्गुणं निर्विशेषं निरीहं परब्रह्मरूपं गणेशं भजेऽहम् गुणातीतमानं चिदानन्दरूपं चिदाभासकं सर्वगं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं गणेशं भजेऽहम् जगत्कारणं कारणज्ञानरूपं सुरादिं सुखादिं गुणेशं गणेशम् जगद्व्यापिनं विश्ववन्द्यं सुरेशं जगद्व्यापिनं विश्ववन्द्यं सुरेशम् परब्रह्मरूपं गणेशं भजेऽहं गणेशं भजेऽहं गणेशं भजेऽहम् अजं निर्विकल्पं निराकारमेकं निरानन्दमानन्दमद्वैतपूर्णम् परं निर्गुणं निर्विशेषं निरीहं परब्रह्मरूपं गणेशं भजेऽहम् गुणातीतमानं चिदानन्दरूपं चिदाभासकं सर्वगं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं गणेशं भजेऽहम् जगत्कारणं कारणज्ञानरूपं सुरादिं सुखादिं गुणेशं गणेशम् जगद्व्यापिनं विश्ववन्द्यं सुरेशं जगद्व्यापिनं विश्ववन्द्यं सुरेशम् परब्रह्मरूपं गणेशं भजेऽहं गणेशं भजेऽहं गणेशं भजेऽहम् अजं निर्विकल्पं निराकारमेकं निरानन्दमानन्दमद्वैतपूर्णम् परं निर्गुणं निर्विशेषं निरीहं परब्रह्मरूपं गणेशं भजेऽहम् गुणातीतमानं चिदानन्दरूपं चिदाभासकं सर्वगं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं गणेशं भजेऽहम् जगत्कारणं कारणज्ञानरूपं सुरादिं सुखादिं गुणेशं गणेशम् जगद्व्यापिनं विश्ववन्द्यं सुरेशं जगद्व्यापिनं विश्ववन्द्यं सुरेशम् परब्रह्मरूपं गणेशं भजेऽहं गणेशं भजेऽहं गणेशं भजेऽहम् अजं निर्विकल्पं निराकारमेकं निरानन्दमानन्दमद्वैतपूर्णम् परं निर्गुणं निर्विशेषं निरीहं परब्रह्मरूपं गणेशं भजेऽहम् गुणातीतमानं चिदानन्दरूपं चिदाभासकं सर्वगं ज्ञानगम्यम्
मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं गणेशं भजेऽहम्। जगत्कारणं कारणज्ञानरूपं सुरादिं सुखादिं गुणेशं गणेशम्। जगद्व्यापिनं विश्ववन्द्यं सुरेशं जगद्व्यापिनं विश्ववन्द्यं सुरेशम्। परब्रह्मरूपं गणेशं भजेऽहं गणेशं भजेऽहं गणेशं भजेऽहम्। अजं निर्विकल्पं निराकारमेकं निरानन्दमानन्दमद्वैतपूर्णम्। परं निर्गुणं निर्विशेषं निरीहं परब्रह्मरूपं गणेशं भजेऽहम्। गुणातीतमानं चिदानन्दरूपं चिदाभासकं सर्वगं ज्ञानगम्यम्। मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं गणेशं भजेऽहम्। जगत्कारणं कारणज्ञानरूपं सुरादिं सुखादिं गुणेशं गणेशम्। जगद्व्यापिनं विश्ववन्द्यं सुरेशं जगद्व्यापिनं विश्ववन्द्यं सुरेशम्। परब्रह्मरूपं गणेशं भजेऽहं गणेशं भजेऽहं गणेशं भजेऽहम्। अजं निर्विकल्पं निराकारमेकं निरानन्दमानन्दमद्वैतपूर्णम्। परं निर्गुणं निर्विशेषं निरीहं परब्रह्मरूपं गणेशं भजेऽहम्। गुणातीतमानं चिदानन्दरूपं चिदाभासकं सर्वगं ज्ञानगम्यम्। मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं गणेशं भजेऽहम्। जगत्कारणं कारणज्ञानरूपं सुरादिं सुखादिं गुणेशं गणेशम्। जगद्व्यापिनं विश्ववन्द्यं सुरेशं जगद्व्यापिनं विश्ववन्द्यं सुरेशम्। परब्रह्मरूपं गणेशं भजेऽहं गणेशं भजेऽहं गणेशं भजेऽहम्। अजं निर्विकल्पं निराकारमेकं निरानन्दमानन्दमद्वैतपूर्णम्। परं निर्गुणं निर्विशेषं निरीहं परब्रह्मरूपं गणेशं भजेऽहम्। गुणातीतमानं चिदानन्दरूपं चिदाभासकं सर्वगं ज्ञानगम्यम्। मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं गणेशं भजेऽहम्। जगत्कारणं कारणज्ञानरूपं सुरादिं सुखादिं गुणेशं गणेशम्। जगद्व्यापिनं विश्ववन्द्यं सुरेशं जगद्व्यापिनं विश्ववन्द्यं सुरेशम्। परब्रह्मरूपं गणेशं भजेऽहं गणेशं भजेऽहं गणेशं भजेऽहम्। अजं निर्विकल्पं निराकारमेकं निरानन्दमानन्दमद्वैतपूर्णम्। परं निर्गुणं निर्विशेषं निरीहं परब्रह्मरूपं गणेशं भजेऽहम्। गुणातीतमानं चिदानन्दरूपं चिदाभासकं सर्वगं ज्ञानगम्यम्।
मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं गणेशं भजेऽहम्। जगत्कारणं कारणज्ञानरूपं सुरादिं सुखादिं गुणेशं गणेशम्। जगद्व्यापिनं विश्ववन्द्यं सुरेशं जगद्व्यापिनं विश्ववन्द्यं सुरेशम्। परब्रह्मरूपं गणेशं भजेऽहं गणेशं भजेऽहं गणेशं भजेऽहम्। अजं निर्विकल्पं निराकारमेकं निरानन्दमानन्दमद्वैतपूर्णम्। परं निर्गुणं निर्विशेषं निरीहं परब्रह्मरूपं गणेशं भजेऽहम्। गुणातीतमानं चिदानन्दरूपं चिदाभासकं सर्वगं ज्ञानगम्यम्। मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं गणेशं भजेऽहम्। जगत्कारणं कारणज्ञानरूपं सुरादिं सुखादिं गुणेशं गणेशम्। जगद्व्यापिनं विश्ववन्द्यं सुरेशं जगद्व्यापिनं विश्ववन्द्यं सुरेशम्। परब्रह्मरूपं गणेशं भजेऽहं गणेशं भजेऽहं गणेशं भजेऽहम्। अजं निर्विकल्पं निराकारमेकं निरानन्दमानन्दमद्वैतपूर्णम्। परं निर्गुणं निर्विशेषं निरीहं परब्रह्मरूपं गणेशं भजेऽहम्। गुणातीतमानं चिदानन्दरूपं चिदाभासकं सर्वगं ज्ञानगम्यम्। मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं गणेशं भजेऽहम्। जगत्कारणं कारणज्ञानरूपं सुरादिं सुखादिं गुणेशं गणेशम्। जगद्व्यापिनं विश्ववन्द्यं सुरेशं जगद्व्यापिनं विश्ववन्द्यं सुरेशम्। परब्रह्मरूपं गणेशं भजेऽहं गणेशं भजेऽहं गणेशं भजेऽहम्। अजं निर्विकल्पं निराकारमेकं निरानन्दमानन्दमद्वैतपूर्णम्। परं निर्गुणं निर्विशेषं निरीहं परब्रह्मरूपं गणेशं भजेऽहम्। गुणातीतमानं चिदानन्दरूपं चिदाभासकं सर्वगं ज्ञानगम्यम्। मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं गणेशं भजेऽहम्। जगत्कारणं कारणज्ञानरूपं सुरादिं सुखादिं गुणेशं गणेशम्। जगद्व्यापिनं विश्ववन्द्यं सुरेशं जगद्व्यापिनं विश्ववन्द्यं सुरेशम्। परब्रह्मरूपं गणेशं भजेऽहं गणेशं भजेऽहं गणेशं भजेऽहम्। अजं निर्विकल्पं निराकारमेकं निरानन्दमानन्दमद्वैतपूर्णम्। परं निर्गुणं निर्विशेषं निरीहं परब्रह्मरूपं गणेशं भजेऽहम्। गुणातीतमानं चिदानन्दरूपं चिदाभासकं सर्वगं ज्ञानगम्यम्।
मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं गणेशं भजेऽहम्। जगत्कारणं कारणज्ञानरूपं सुरादिं सुखादिं गुणेशं गणेशम्। जगद्व्यापिनं विश्ववन्द्यं सुरेशं जगद्व्यापिनं विश्ववन्द्यं सुरेशम्। परब्रह्मरूपं गणेशं भजेऽहं गणेशं भजेऽहं गणेशं भजेऽहम्। अजं निर्विकल्पं निराकारमेकं निरानन्दमानन्दमद्वैतपूर्णम्। परं निर्गुणं निर्विशेषं निरीहं परब्रह्मरूपं गणेशं भजेऽहम्। गुणातीतमानं चिदानन्दरूपं चिदाभासकं सर्वगं ज्ञानगम्यम्। मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं गणेशं भजेऽहम्। जगत्कारणं कारणज्ञानरूपं सुरादिं सुखादिं गुणेशं गणेशम्। जगद्व्यापिनं विश्ववन्द्यं सुरेशं जगद्व्यापिनं विश्ववन्द्यं सुरेशम्। परब्रह्मरूपं गणेशं भजेऽहं गणेशं भजेऽहं गणेशं भजेऽहम्। अजं निर्विकल्पं निराकारमेकं निरानन्दमानन्दमद्वैतपूर्णम्। परं निर्गुणं निर्विशेषं निरीहं परब्रह्मरूपं गणेशं भजेऽहम्। गुणातीतमानं चिदानन्दरूपं चिदाभासकं सर्वगं ज्ञानगम्यम्। मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं गणेशं भजेऽहम्। जगत्कारणं कारणज्ञानरूपं सुरादिं सुखादिं गुणेशं गणेशम्। जगद्व्यापिनं विश्ववन्द्यं सुरेशं जगद्व्यापिनं विश्ववन्द्यं सुरेशम्। परब्रह्मरूपं गणेशं भजेऽहं गणेशं भजेऽहं गणेशं भजेऽहम्। अजं निर्विकल्पं निराकारमेकं निरानन्दमानन्दमद्वैतपूर्णम्। परं निर्गुणं निर्विशेषं निरीहं परब्रह्मरूपं गणेशं भजेऽहम्। गुणातीतमानं चिदानन्दरूपं चिदाभासकं सर्वगं ज्ञानगम्यम्। मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं गणेशं भजेऽहम्। जगत्कारणं कारणज्ञानरूपं सुरादिं सुखादिं गुणेशं गणेशम्। जगद्व्यापिनं विश्ववन्द्यं सुरेशं जगद्व्यापिनं विश्ववन्द्यं सुरेशम्। परब्रह्मरूपं गणेशं भजेऽहं गणेशं भजेऽहं गणेशं भजेऽहम्। अजं निर्विकल्पं निराकारमेकं निरानन्दमानन्दमद्वैतपूर्णम्। परं निर्गुणं निर्विशेषं निरीहं परब्रह्मरूपं गणेशं भजेऽहम्। गुणातीतमानं चिदानन्दरूपं चिदाभासकं सर्वगं ज्ञानगम्यम्।
मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं गणेशं भजेऽहम्। जगत्कारणं कारणज्ञानरूपं सुरादिं सुखादिं गुणेशं गणेशम्। जगद्व्यापिनं विश्ववन्द्यं सुरेशं जगद्व्यापिनं विश्ववन्द्यं सुरेशम्। परब्रह्मरूपं गणेशं भजेऽहं गणेशं भजेऽहं गणेशं भजेऽहम्। अजं निर्विकल्पं निराकारमेकं निरानन्दमानन्दमद्वैतपूर्णम्। परं निर्गुणं निर्विशेषं निरीहं परब्रह्मरूपं गणेशं भजेऽहम्। गुणातीतमानं चिदानन्दरूपं चिदाभासकं सर्वगं ज्ञानगम्यम्। मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं गणेशं भजेऽहम्। जगत्कारणं कारणज्ञानरूपं सुरादिं सुखादिं गुणेशं गणेशम्। जगद्व्यापिनं विश्ववन्द्यं सुरेशं जगद्व्यापिनं विश्ववन्द्यं सुरेशम्। परब्रह्मरूपं गणेशं भजेऽहं गणेशं भजेऽहं गणेशं भजेऽहम्। अजं निर्विकल्पं निराकारमेकं निरानन्दमानन्दमद्वैतपूर्णम्। परं निर्गुणं निर्विशेषं निरीहं परब्रह्मरूपं गणेशं भजेऽहम्। गुणातीतमानं चिदानन्दरूपं चिदाभासकं सर्वगं ज्ञानगम्यम्। मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं गणेशं भजेऽहम्। जगत्कारणं कारणज्ञानरूपं सुरादिं सुखादिं गुणेशं गणेशम्। जगद्व्यापिनं विश्ववन्द्यं सुरेशं जगद्व्यापिनं विश्ववन्द्यं सुरेशम्। परब्रह्मरूपं गणेशं भजेऽहं गणेशं भजेऽहं गणेशं भजेऽहम्। अजं निर्विकल्पं निराकारमेकं निरानन्दमानन्दमद्वैतपूर्णम्। परं निर्गुणं निर्विशेषं निरीहं परब्रह्मरूपं गणेशं भजेऽहम्। गुणातीतमानं चिदानन्दरूपं चिदाभासकं सर्वगं ज्ञानगम्यम्। मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं गणेशं भजेऽहम्। जगत्कारणं कारणज्ञानरूपं सुरादिं सुखादिं गुणेशं गणेशम्। जगद्व्यापिनं विश्ववन्द्यं सुरेशं जगद्व्यापिनं विश्ववन्द्यं सुरेशम्। परब्रह्मरूपं गणेशं भजेऽहं गणेशं भजेऽहं गणेशं भजेऽहम्। अजं निर्विकल्पं निराकारमेकं निरानन्दमानन्दमद्वैतपूर्णम्। परं निर्गुणं निर्विशेषं निरीहं परब्रह्मरूपं गणेशं भजेऽहम्। गुणातीतमानं चिदानन्दरूपं चिदाभासकं सर्वगं ज्ञानगम्यम्।
मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं गणेशं भजेऽहम्। जगत्कारणं कारणज्ञानरूपं सुरादिं सुखादिं गुणेशं गणेशम्। जगद्व्यापिनं विश्ववन्द्यं सुरेशं जगद्व्यापिनं विश्ववन्द्यं सुरेशम्। परब्रह्मरूपं गणेशं भजेऽहं गणेशं भजेऽहं गणेशं भजेऽहम्। अजं निर्विकल्पं निराकारमेकं निरानन्दमानन्दमद्वैतपूर्णम्। परं निर्गुणं निर्विशेषं निरीहं परब्रह्मरूपं गणेशं भजेऽहम्। गुणातीतमानं चिदानन्दरूपं चिदाभासकं सर्वगं ज्ञानगम्यम्। मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं गणेशं भजेऽहम्। जगत्कारणं कारणज्ञानरूपं सुरादिं सुखादिं गुणेशं गणेशम्। जगद्व्यापिनं विश्ववन्द्यं सुरेशं जगद्व्यापिनं विश्ववन्द्यं सुरेशम्। परब्रह्मरूपं गणेशं भजेऽहं गणेशं भजेऽहं गणेशं भजेऽहम्।